हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि। यथा भवन्तः प्रायः सर्वे जानन्त्येव यद् इदानीं कारकप्रकरणम् अनुदिनं प्रचलति। अद्य कारकप्रकरणस्य यत् सूत्रं वर्तते अकर्तरि ऋणे पंचमी इति सूत्रम्। एतस्मात् सूत्रादारभ्य अद्य अध्यापनं कारयामि। तत्र भवन्तः जानन्ति यत् अस्मिन् सूत्रे त्रीणि पदानि सन्ति। अकर्तरि इत्येकं पदं, ऋणे इति द्वितीयं पदं, पंचमी इति तृतीयं पदं। पंचमी यत् पदं विद्यते तत्तु विधेयपरम्, अर्थात अनेन सूत्रेण पंचम्याः विधानं भवति। किन्तु पंचम्याः विधानं कुत्र भवति इति जिज्ञासायां पदद्वयम् उपात्तम्, अकर्तरि अथ च ऋणे इति। तत्र अकर्तरि इत्यस्य को अर्थः तो क्री धातोः त्रिच प्रत्यये कृते सति कर्तृशब्दः निष्पद्यते। सप्तम्याः एकवचने कर्तरि इति भवति, न कर्तरि अकर्तरि इति, अर्थात कर्तृकारकं परित्यज्य। कर्तृकारकं परित्यज्य यत् ऋणवाचकं प्रातिपदिकं तस्मात् प्रातिपदिकात् पंचमी विभक्ति भवति। तो ऋणवाचकात् प्रातिपदिकात् अनेन सूत्रेण पंचमी विभक्ति विधीयते। तदा भवन्तः विचारयन्तु यद् लोके ऋणवाचकं प्रातिपदिकं किं भवति। किं स्वतः ऋणशब्दः एव ऋणवाचकः अथवा अन्यः अपि कश्चन शब्दः। तो अन्यः अपि कश्चन शब्दः भवति, यथा सत् शब्दः। सत् शब्दः यद्यपि धनवाचकः, द्रव्याणां वाचकः सत् शब्दः, रूप्यकाणां वाचकः सत् शब्दः, किन्तु यः जनः सत् रूप्यकाणि गृह्णाति चेत् तदा सत् रूप्यकं तदानीं किं विद्यते, अत्र ऋणम् एव इति। अतः कर्तृकारकं वर्जयित्वा ऋणवाचकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् किं भवति, पंचमी विभक्ति भवति। किन्तु सामान्य ऋणवाचकात् प्रातिपदिकात् नैव पंचमी विभक्ति जायते। किन्तु यद् ऋणं बन्धनस्य कारणं, यद् ऋणं पराधीनस्य कारणं भवति तद् ऋणवाचकादेव पंचमी विभक्ति। यथा उदाहरणं दत्तं यत् सतातबद्धः, तो देवदत्तः सतातबद्धः। तत्र बन्धधात्वर्थक्रिया निरूपितं कर्तृत्वं देवदत्ते वर्तते। अतः देवदत्त किमस्ति, कर्तृकारकं। तस्य देवदत्तस्य बन्धने हेतुभूतं किमस्ति, तो देवदत्तस्य बन्धने हेतुत्वेन विद्यते अत्र सत् इति। अतः बन्धधात्वर्थक्रिया निरूपितं कर्तृत्वं नास्ति सत्पदार्थे। अतः कर्तृवर्जितं जातं, कर्तृभिन्नं जातम्। अथ च बन्धनस्य हेतुः विद्यते, बन्धनस्य कारणं विद्यते। अतः कर्तृभिन्नं बंधन हेतुभूतं यत् सत् शब्दः तस्मात् सत् शब्दात् पंचमी विभक्ति जायते। सतात् देवदत्तः सतातबद्धः। अत्र बन्धधातोः यः अक्ता प्रत्ययः विद्यते सः अक्ता प्रत्ययः कर्तरि रूपे अर्थे। यदि कर्मणि अक्ता स्यात् तदा कर्तुः अनुक्तत्वेन तृतीया स्यात्
अतः अवश्यमेव बंध धातोः कर्तरि रूपे अर्थे अक्ता प्रत्ययः स्वीकर्तव्यः। यदा कर्तरि अक्ता प्रत्ययः तदा कर्तरि प्रत्ययार्थः आश्रयः, तस्य आश्रयः कः अस्ति? देवदत्तः। अतः देवदत्तवृत्तिकर्तृत्वस्य उक्तत्वेन उक्ते कर्तरि प्रथमा विभक्तिः, तो देवदत्तात् सतात् बद्धः। पूर्वसूत्रात् अष्टाध्यायी क्रमे एतद् सूत्रात् पूर्वं हेतोः इति सूत्रं विद्यते। अतः हेतु इति सूत्रस्य अनुवृत्तिरागच्छति अस्मिन् सूत्रे। तदेव लिखितं कर्तृवर्जितं यद् ऋणं हेतुभूतम्। तो अस्मिन् सूत्रे पूर्वसूत्रात् हेतुपदस्य अनुवृत्तिः, हेतुपदानुवृत्तौ अस्ति किंचिद वैलक्षण्यं। तच्च वैलक्षण्यम् इदमस्ति यद् पूर्वसूत्रे हेतुपदेन लौकिकः हेतुः गृह्यते। यथा अहं स्मरामि यद् एकस्मिन् प्रसंगे अहम् उक्तवान् आसम् यद् हेतुः द्विविधः भवति। एकः शास्त्रीयः हेतुः, अपरश्च लौकिकः हेतुः। तत्प्रयोजको हेतुश्च इत्यनेन सूत्रेण यत्र हेतुसंज्ञा जायते, यस्य प्रयोजकस्य हेतुसंज्ञा जायते तत् सः हेतुः शास्त्रीयः हेतुः। लोके च दंडादि लोके च घटं प्रति ये दंडादि कारणानि सन्ति, ते लौकिका तेषां लौकिक हेतुत्वेन ग्रहणं भवति। अतः हेतुः द्विविधः, एकः शास्त्रीयः अपरश्च लौकिकः। हेतौ इत्यस्मिन् सूत्रे लौकिकस्यैव हेतोः ग्रहणं भवति। यदि लौकिक हेतोरेव ग्रहणं पूर्वसूत्रे लौकिक हेत्वर्थवाचकस्य हेतुशब्दस्य यदि अस्मिन् सूत्रे अनुवृत्तिरागच्छति चेत् तदा लौकिकस्यैव हेतोः ग्रहणं कर्तव्यं। किन्तु अत्र कर्तृत्वेन लौकिक हेतोः ग्रहणं न भवति, किन्तु तत्प्रयोजको हेतुश्च इत्यनेन यस्य कर्तृसंज्ञा भवति, तत्प्रयोजको हेतुश्च इत्यनेन यस्य हेतुसंज्ञा प्रयोजकस्य तस्यैव कर्तृसंज्ञापि भवति। अतः अत्र कर्तृकारकत्वेन प्रयोजकरूप हेतुरेव गृह्यते, किन्तु अत्र पंचमी प्रतिपादनीया भवति। तेन सूत्रेण तृतीया प्रतिपादनीया भवति। अतः तृतीया विधाने लौकिक हेतोः ग्रहणं, पंचमी विधाने च शास्त्रीय हेतोरपि ग्रहणं भवति, शास्त्रीय हेतोरपि ग्रहणं क्रियते। एतस्मात् कर्तृभिन्नं कारकं जातं देवदत्तिति। तद्देवदत्तस्य बन्धनस्य हेतुः किमस्ति? सत् इति। अतः सत् इत्यस्य सत् शब्दात् पंचमी विभक्तिः सताद्बद्धः। अकर्तरीति किं? यानी कर्तृवर्जितं यत् कारकं तस्मिन् कारके एव पंचमी विभक्तिः। यदि कर्तृ संज्ञा जाता चेत तदा पंचमी विभक्ति न भवति। उदाहरणं दत्तं यद् सतेन बन्धितः। तो सतेन बन्धितः इदम यद् वाक्यम् उक्तं दीक्षितेन तन्मात्रमेव न हि वाक्यस्वरूपं भवति, किन्तु उत्तमरणेन सतेन अधमरणः बन्धितः इति अस्ति संपूर्णं वाक्यं। निखिलं वाक्यमस्ति उत्तमरणेन सतेन अधमरणः बन्धितः। एकः भवति उत्तमरणः, अपरश्च भवति अधमरणः। यः ऋणं गृह्णाति सः अधमरणः भवति, यः
ऋणं ददाति सः उत्तमर्णः भवति। अतः अथ च अत्र बन्धधातोः णिच् प्रत्यये कृते सति अक्ता प्रत्ययः भवति। एवं रीत्या बन्धितः इति शब्दस्य साधुता जायते। तो अत्र विचारणीयं यद् कः प्रयोजकः कश्च प्रयोज्यः। तो अत्र प्रयोजकः भवति सत् इति, प्रयोज्यः भवति अधमरणः इति। अतः सत् शब्दे सत् शब्दे हेतु तत्प्रयोजको हेतुश्च इत्यनेन सूत्रेण सत् शब्दस्य हेतुसंज्ञा भी भवति। यस्य हेतुसंज्ञा तस्य कर्तृसंज्ञापि क्रियते तेन सूत्रेण। अतएव तत्र चकार ग्रहणं कृतं तद प्रयोजको हेतुश्च कर्तृप्रयोजकस्य हेतुसंज्ञा चकारात् कर्तृसंज्ञा। तो सत् शब्दः हेतुसंज्ञकः अपि विद्यते प्रयोजकत्वेन, अथ च कर्तृसंज्ञकः अपि विद्यते हेतुशब्दः। यदि यस्मिन् सूत्रे अकर्तरिति पदं न स्यात् तदा कर्तृकारकस्यापि कर्तृकारकेऽपि पंचमी विभक्तिः स्यात् तन्माभूत्। एतदर्थं सूत्रे अकर्तरिति पदस्य ग्रहणं कृतं। यदि कर्तृकारके पंचमी विभक्ति स्याद् तदा सतेन इत्यत्र सतिति पदात् तृतीयापेक्षया पंचमी विभक्तिरेव स्यात् तन्माभूत्। एतदर्थमेव सूत्रे अकर्तरिति पदस्य ग्रहणं कृतम्। अतः संपूर्णं वाक्यम् अवश्यमेव स्मरणीयं यद् सतेन उत्तमरणेन अधमरणः बन्धितः। उत्तमरणेन अधमरणः बन्धितः कारणं सतेन बन्धितः। अत्र कर्तृत्वमेव विद्यते न तु तद्भिन्नत्वम्। अतः न पंचमी किन्तु तृतीया एव। अग्रिमं सूत्रमस्ति विभाषा गुणे ऐस्त्रियाम्। अत्र विभाषा इति एकं पदं, गुणे इति द्वितीयं पदं, ऐस्त्रियाम् इति तृतीयं पदं। भवन्तः प्रायः जानन्ति सर्वे यद् विभाषा पदं यत्र कुत्रापि पठितं व्याकरणे तत्तु भावाभाव अन्यतर विधायकत्वं भवति। अथ च गुणे ऐस्त्रियां स्त्रीत्वमपि जानन्ति भवन्तः। नैस्त्री ऐस्त्री अथवा नैस्त्रियाम् ऐस्त्रियामिति अर्थात् स्त्री भिन्ने। ये शब्दाः स्त्रीलिङ्गवाचकाः तेभ्यः ये शब्दाः स्त्रीलिङ्गवाचकाः तेभ्यः शब्देभ्यः भिन्नाः ये शब्दाः। तस्मादेव पंचमी विभक्तिः येषां शब्दानां स्त्रीत्वविशिष्टे पाठः येषां शब्दानां या येषु यैः शब्दैः स्त्रीत्वं द्योत्यते तेषु शब्देषु पंचमी विभक्तिः न भवति इति स्त्रियाम् इत्यस्य अर्थः। विभाषा तु जानन्त्येव गुणशब्दः अत्र आगतः अस्मिन् सूत्रे। तत्र गुणपदेन व्याकरणेपि अनेकेषु सूत्रेषु गुणपदमागतं। यथा आदेङ्गुणः, यथा मिदेर्गुणः, यथा बोतो गुणवचनात्, यथा ओर्गुणः। अतः व्याकरणे व्याकरणसूत्रेषु भगवता पाणिनिना अनेकेषु सूत्रेषु गुणपदघटितम् उच्चरितम्। पाणिनिना गुणपदघटितं सूत्रम् उच्चरितं, किन्तु न्यायशास्त्रेपि या दर्शनान्तरेपि गुणानां परिगणना कृता वर्तते। यथा न्यायशास्त्रे 24 गुणाः भवन्ति रूप रस गंध स्पर्श संख्या परिमाण इत्यादि रीत्या। एवमेव सांख्यशास्त्रेपि गुणानां लक्षणं कृतं वर्तते। यथा सत्व रज तम इति गुणपदेन गृह्यन्ते सांख्यशास्त्रे। एवमेव
प्रायः सर्वेषु दर्शनेषु गुणपदस्य चर्चा कृता वर्तते। तत्र विचारणीयं यद् विभाषा गुणे अस्त्रियाम् इत्यस्मिन् सूत्रे यत् गुणपदं पठितं तत् तेन गुणपदेन किं गृह्यते, गुणपदवाच्यः कः भवति, किं रूपरसगन्धस्पर्श इत्यादि 24 संख्याकाः ये गुणवाचकाः शब्दाः तेषां ग्रहणम्, अथवा सत्वरजतम इत्यादि रीत्या ये सांख्यशास्त्रस्वीकृताः गुणाः तेषां ग्रहणम्, अथवा व्याकरणेपि भिन्न भिन्न सूत्रे भिन्न भिन्न स्वरूपं भवति गुणस्य, यथा आदेङ्गुणः इत्यत्र गुणपदेन वर्णत्रयाणां ग्रहणम्, ओर्गुणः इत्यत्रापि तेषामेव ग्रहणं, मेदेर्गुणः इत्यत्रापि तेषामेव ग्रहणं, किन्तु बोतो गुणवचनात् इत्यस्मिन् सूत्रे गुणपदेन वर्णत्रयाणां ग्रहणं न भवति। तत्र गुणपदेन केषां ग्रहणम् इति जिज्ञासायां ग्रन्थकृता उक्तं यत् सत्वं निविशते अपैति पृथक जातिषु दृश्यते आधेयश्च अक्रियाजश्च सो सत्व प्रकृतिर्गुणः। एवंच बोतो गुणवचनात् इत्यस्मिन् सूत्रे भगवता भाष्यकारेण यत् गुणानां या परिभाषा कृता या यया परिभाषया गुणानां ग्रहणं भवति ते गुणाः एव अत्र विभाषा गुणे ऐस्त्रियाम् इत्यनेन सूत्रेण गुणशब्देन तेषामेव गुणानां ग्रहणं भवति नान्येषां। तो तत्र पूर्वं उपपादनीयम् अवश्यमेव विचारणीयं विद्यते यद् सत्त्वे निविष्टे अपैति पृथक् जातिषु दृश्यते आधेयश्च अक्रियाजश्च सोसत्व प्रकृतिर्गुणः इति लक्षणलक्षितस्य गुणस्य किं स्वरूपम् इति। तो तत्र इदं ध्यातव्यं यद् भवन्तः विचारयन्तु, कश्चन जनः कथयति गौः वाहिकः, वाहिको नाम पुरुषः, गौः इति तु पशुः विद्यते, पशौ जाड्यत्वं मान्द्यत्वं च स्वाभाविकम्। तो पशौ यद् जाड्यत्वं यद् मान्द्यत्वं च विद्यते तद् जाड्यत्वरूपगुणस्य यदा वाहिकरूपे पुरुषे आरोप्यते तदा गौर्वाहिकः इति प्रयोगः भवति। एवमेव यथा कश्चन कथयति पटुः, अयं बालकः पटुः, तो तत्र कः अस्ति गुणः, तो पटुत्वं गुणः, पटुत्वं च बालके आरोप्यते अतः पटुः बालकः इत्यनेन किम् आयाति यद् केचन गुणाः एवं भवन्ति यद् द्रव्ये समवाय संबंधेन तिष्ठन्ति, किन्तु केचन गुणाः एवमपि भवन्ति यद् पूर्वं गुणम् अभिदधाति अनन्तरम् अभेदेन द्रव्यम् अभिदधाति। यथा मया उक्तं पटुः बालकः, तो तत्र पटुः न गुणपदेन पटोर्ग्रहणं न भवति, गुणपदेन पटुत्वस्य ग्रहणं भवति। तो पटुशब्दः पटुत्वम् अभिधाय यदा बालकेन सह अभेदान्वयी भवति तदा सः द्रव्यवाचकः। अतः पटुशब्दस्य स्वभावः द्विविधः जातः, गुणस्यापि वाचकः भवति द्रव्यस्यापि वाचकः भवति, उभयधर्मविशिष्टः। तो पटुत्वेन गुणस्य वाचकः अथ च बालकपदार्थेन सह अभेदान्वये जाते द्रव्यस्य वाचकः एवं भूतानां गुणानां ग्रहणं भवति सत्त्वे निविष्टे अपैति पृथक् जातिषु दृश्यते इत्यादि अनया कारिकया एषां प्रतिपादनं कृतं।
येषां गुणानां प्रतिपादनं कृतं तेषां विभाषा गुणे स्त्रियाम् इत्यस्मिन् सूत्रे गुणपदेन सत्त्वे निविष्टे इति कारिकया लक्षितः यः गुणः लक्षिताः ये गुणाः तेषां गुणानामेव ग्रहणं भवति। किन्तु तेपि गुणाः यद बन्धनस्य कारणानि भवन्ति चेत तदा तस्मात् गुणवाचकात् पंचमी विभक्ति भवति। यथा उदाहरणं दत्तम् अतएव विवरणे उक्तं गुणे हेतौ स्त्रीलिंगे। गुणे अर्थात गुणवाचकः यः शब्दः हेतुभूतः न गुणवाचकः शब्दः कथं स्यात् हेतुभूतः स्त्रीलिंगे पंचमी वा स्यात्। उदाहरणं यथा दत्तं जाड्यात् बद्धः। कः बद्धः? देवदत्तः बद्धः। तो देवदत्तः जाड्यात् बद्धः। अत्र जाड्यत्वं गुणं कुत्र वर्तते? तो जाड्यत्वं गुणः विद्यते यद्यपि स्वभावतः पशौ, किन्तु मनुष्याः अपि विचारशून्याः भवन्ति। एकं प्रसङ्गं स्मरामि यद् पंचतंत्रे एका पंक्तिः उक्ता यद् शास्त्राणि अधीत्यपि भवन्ति मूर्खाः। शास्त्राणि अधीत्य अपि जनाः मूर्खाः भवन्ति। ये लोकाचार विवर्जिताः। ये लोक व्यवहारं न जानन्ति। लोके ये जनाः तैः जनैः सह कीदृशः व्यवहारः कर्तव्यः, मात्रा सह कीदृशः व्यवहारः, पित्रा सह कीदृशः व्यवहारः, अथ च भ्रात्रा सह कीदृशः व्यवहारः इति कश्चन नियमः जानन्ति। शास्त्रे पठितमपि यद् अस्मदीयम् इदं कर्तव्यं, किन्तु ज्ञात्वा अपि आचरणं न तथा विधं कुर्वन्ति। तेपि अपि मूर्खाः एव भवन्ति। तो उक्तं शास्त्राणि अधीत्यपि भवन्ति मूर्खाः। अत्रापि जाड्य शब्दः गुणवाचकः। जाड्य शब्दः गुणवाचकः अप्रधानत्वात्। तो जाड्य यश्च गुणः अस्ति गुणवाचकः यः जाड्य शब्दः सः बंधन हेतुः देवदत्तः जाड्यात् बन्धः। अर्थात देवदत्तः बंधनं प्राप्तवान्। तत्र बंधनं प्राप्तवान् इत्यत्र बंधन